प्रार्थनया प्रारंभं कुर्मः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। जगतः पितरौ वागर्थाविव सम्पृक्तौ पार्वती परमेश्वरौ प्रणम्य वर्गस्य प्रारंभं कुर्मः। आदौ कालिदासस्य उक्तिमेकां दृष्ट्वा अनन्तरम् अलङ्कारं प्रति गच्छामः। रविपीतजला तपात्यये पुनरोघेन हि युज्यते नदी। रविपीतजला नदी ग्रीष्मकाल अवसाने पुनः जलप्रवाहयुक्ता भवति। रविपीतजला नदी तपात्यये ग्रीष्मकाल समापनानन्तरं समापनानन्तरं वर्षाकालः भवति। वृष्टिकारणेन पुनः नदी प्रवाहयुक्ता भवति। एवमेव कदाचित् सन्दर्भवशात् अस्माकं जीवने क्लेशः आगच्छेत्, लोके कोरोनाख्य रोगः प्रसृतः भवेत्, किन्तु सर्वथा एवमेव भवति इत्यर्थः न। तस्य परिवर्तनं भवत्येव। किञ्चित् काल अनन्तरं पुनः पूर्ववत् वयं सुखेन अस्माकं कार्यं कर्तुं शक्नुमः एव। अतः यदा कदाचित् अस्माकं जीवने क्लेशः अस्ति, आगच्छति, क्लेशं वयम् अनुभवामः, तदा मनसि दृढरूपेण चिन्तयामः, एषः क्लेशः तात्कालिकरूपेण एव तिष्ठति, तस्य परिवर्तनं भवत्येव, पूर्ववत् अहं सुखेन कार्यं करोमि इति सन्तोषेण वयं चिन्तनं कुर्मः। अस्माकं चिन्तनानुसारम् अस्माकं जीवने सन्तोषः आगच्छति एव। इदानीम् अद्यतन उपमालङ्कार विषये कालिदासः उपमानरूपेण दीपं स्वीकृत्य प्रदर्शयति। दीपः उपमानम् अस्ति। तादृशश्लोकानां दर्शनं स्पर्शनं वयं कुर्मः। तस्मिन् विषये वयं चिन्तनं कुर्मः। अहं पूर्वम् उक्तवान्, तया सह पूतश्च विभूषितश्च इति। हिमवान् पार्वत्याः कारणेन, पुत्र्या पार्वत्याः सः पूतः, हिमवान् पूतः, विभूषितः च। तस्मिन् सन्दर्भे कालिदासः उदाहरणम् एकं दत्तवान्। तत्र दीपः आगच्छति। दीपः पूतश्च विभूषितश्च। कथं? शिख एव दीपः प्रभामहत्या शिख एव दीपः। अत्यधिकं जाज्वल्य प्रकाशयुक्त दीपः यथा भवति तथा शिखया ज्वालया यदा दीपः पूतः विभूषितः च भवति, तथा तया पार्वत्या, पुत्र्या पार्वत्या सः हिमवान् पूतः विभूषितश्च। एकम् उदाहरणं तत्र दीपः उपमानरूपेण प्रदर्शितः अस्ति। एवं
अन्यत्रापि प्रदर्शयति कालिदासः। प्रवर्तितो दीप इव प्रदीपात्, दीपात् दीपः इव। अत्र सन्दर्भः अस्ति पिता यथा अस्ति तथा पुत्रः अस्ति। पिता रूपवान् अस्ति, वीर्ययुक्तः अस्ति, उत्तमगुणयुक्तः अस्ति, तथा पुत्रः अपि अस्ति इति वर्णनं करोति। रूपं तदोजस्वी तदेव वीर्यं तदेव नैसर्गिक उन्नतत्वं न कारणात् स्वात् बिभिदे कुमारः प्रवर्तितो दीप इव प्रदीपात्। इदानीं सामान्यं दीपात् दीपज्वालनं वयं कुर्मः। अस्माकं कार्यक्रमेषु शुभारम्भं कथं कुर्मः? दीपप्रज्वालनेन। पूर्वम् एकः दीपः भवति, तस्मात् दीपात् अन्यस्य दीपस्य प्रज्वालनं वयं कुर्मः। प्रदीपात् दीपः। तदा दीपद्वयम् अस्ति। प्रथमम् एकः दीपः ज्वलति, तस्मात् दीपात् अन्यम् एकं दीपं ज्वालयामः। तदा दीपयोर्मध्ये भेदः भवति वा? तस्य रूपं समानं भवति, तस्य वीर्यं समानं भवति, तस्य गुणः नाम अन्धकारनिवारणगुणः अस्ति, सर्वत्र प्रकाशं प्रसारयति, गुणः समानः भवति। तथा यथा पिता रूपवान् अस्ति, वीर्यवान् अस्ति, उत्तम गुणसम्पन्नः अस्ति, तथा पुत्रः अपि रूपवान् अस्ति, वीर्यवान् अस्ति, स्वभावेन उत्तम गुणसम्पन्नः अस्ति। इदानीं जनकात् जातः अस्ति पुत्रः, जनकः इव अस्ति तस्य स्वरूपं, तस्य गुणः सर्वम्। अतः कथमिव अस्ति? तत्र द्वयोर्मध्ये भेदः भवति वा? भेदः नास्ति एव। अतः उदाहरणं वदति, एकस्मात् दीपात् अन्य दीपं प्रज्वालयामः, द्वयोर्मध्ये भेदः न भवति किल? एवमेव पितृपुत्रयोर्मध्ये भेदः नास्ति इति वर्णयति। प्रवर्तितो दीप इव प्रदीपात्, प्रदीपात् प्रवर्तितः दीपः इव। नाम अत्र अभेदः प्रदर्शितः, अत्र उपमालङ्कारः विद्यते। अन्यः सन्दर्भः अस्ति। इन्दुमती स्वयंवर सन्दर्भः। तस्मिन् सन्दर्भे कालिदासः वर्णनं करोति। स्वयंवर सभा अस्ति, सभायां विभिन्नात् देशात् समागताः महाराजाः उपविष्टाः सन्ति, प्रतीक्षमाणाः सन्ति। इन्दुमती आगच्छति, मम कंठे मालां स्थापयति, अर्पयति, मामेव
पतिरूपेण स्वीकरोति अङ्गीकरोति इति एकैकः अपि एवं चिन्तयन् स्वस्व आसने उपविष्टः अस्ति। इदानीं दमयन्त्याः इन्दुमत्याः आगमनम्। इन्दुमती आगच्छति। प्रथमम् एकः महाराजः अस्ति, तस्य पुरतः सा तिष्ठति। तदा इन्दुमत्याः सखी तस्य विवरणं करोति, कीदृशः सः इति तस्य परिचयं करोति। श्रुत्वा तं त्यक्त्वा समीपे अन्यः महाराजः अस्ति, तस्य पुरतः तिष्ठति। एवम् एकैकस्य महाराजस्य पुरतः तिष्ठति। तस्य विषये ज्ञात्वा तं त्यक्त्वा समीपं विद्यमानम् अन्यं महाराजं गच्छति। यदा इन्दुमती एकस्य महाराजस्य पुरतः तिष्ठति, तदा महाराजस्य मुखे प्रसन्नता अस्ति, मनसि विश्वासः अस्ति। निश्चयेन इन्दुमती मां परिणयति, निश्चयेन माम् अङ्गीकरोति, मम कण्ठे मालाम् अर्पयति इति। किन्तु किञ्चित् समयानन्तरं सा तं त्यक्त्वा, तत् स्थानं त्यक्त्वा अग्रे गच्छति। इदानीं तस्य मुखे शोभा गता, प्रकाशः गतः, तस्य मनसि विश्वासः नष्टः, अतः अतीव खिन्नः अस्ति। एतदेव सन्दर्भः अस्ति। अस्मिन् सन्दर्भे सः एकम् उदाहरणं ददाति। राजमार्गः अस्ति। राजमार्गे पार्श्वद्वयेपि भवनानि, राजभवनानि सन्ति। इदानीम् एकस्य भवनस्य पुरतः दीपप्रकाशः अस्ति। नाम सः दीपस्य प्रकाशः भवनस्य उपरि पतति, तदा कीदृशः भवति भवनस्य रूपं? प्राज्वल्यमानं रूपं भवति, सम्यक् ज्वलति, प्रज्वलति भवनं। यदा दीपः अग्रे गच्छति तत्र अन्धकारः भवति, तस्य वर्णः नष्टः भवति, प्रकाशः नष्टः भवति। एवमेव इति वर्णयति। संचारिणी दीपशिखेव रात्रौ यं यं व्यतीयाय पतिं वरासा नरेन्द्र मार्गाट्ट इव प्रपेदे विवर्ण भावं सस भूमिपालः। भूमिपालः महाराजः, नृपतिः, यं यं व्यतीयाय सा गच्छति, तीर्त्वा गच्छति, तं त्यक्त्वा अग्रिम आसने यः अस्ति तत्र गच्छति। यं यं त्यक्त्वा सा गच्छति, सः भूपालः, सः भूपालः कीदृशः अस्ति? नरेन्द्र मार्गाट्ट इव प्रपेदे। तत्र राजमार्गे विद्यमान भवनस्य वर्णभेदः भवति। प्रथमं रात्रिकालः, रात्रिकाले दीपप्रकाशः अस्ति भवनस्य पुरतः, अतः सम्यक्
प्रकाशयुक्तः अस्ति, युक्तमस्ति भवनं, राजभवनं प्रकाशयुक्तमस्ति, किन्तु यदा दीपः अग्रे चलति तदा तस्य वर्णभेदः भवति। विवर्णभावं प्रभेदे, वर्णविकारः भवति। पूर्वं प्रकाशः, इदानीम् अन्धकारः। एवमेव महाराजस्य पुरतः यदा इन्दुमती तिष्ठति तदा महाराजस्य मुखे प्रकाशः अस्ति, विश्वासः अस्ति मनसि, अतः तस्य मुखे प्रकाशः अस्ति। यदा तं त्यक्त्वा अग्रे गच्छति तस्य मुखे दुःखमेव अस्ति, विश्वासः नष्टः अस्ति, अतः तस्य मुखे दुःखं भवति, सः दुःखितः भवति, अतः अंधकारः अस्ति। अतः इदानीं सामान्यं समुद्रतीरे वयं पश्यामः, तत्र लाइट हाउस इति एकं भवति। तत् सर्वदा चलति, दीपः चलति। यत्र प्रकाशः पतति तदा वस्तु सम्यक् दृश्यते। यदा प्रकाशः गच्छति वस्तु न दृश्यते, तत्र अंधकारः भवति। एवमेव संचारिणी दीपशिखा एकत्र न तिष्ठति, दीपशिखा एकत्र न तिष्ठति, अग्रे अग्रे गच्छति, चलति। तादृशी दीपशिखा, संचारिणी दीपशिखा। कदा? रात्रौ, रात्रि समये यदा दीपशिखा चलति, कुत्र चलति? राजमार्गे विद्यमान, राजमार्गे चलति। राजमार्गे भवनानि सन्ति। यदा भवनस्य पुरतः दीपः अस्ति तदा भवनं प्रकाशयुक्तमस्ति। यदा भवनात् अग्रे गच्छति तदा भवने अंधकारः भवति। एवं भूपालः अपि प्रथमं प्रकाशयुक्तः, आनन्दयुक्तः, विश्वासयुक्तः आसीत्। यदा सा अन्यत्र गच्छति, तं त्यक्त्वा गच्छति, तदा सः दुःखितः भवति, तस्य मुखे अंधकारः भवति, तस्य विश्वासः नष्टः भवति इति दीपं स्वीकृत्य, उपमानरूपेण स्वीकृत्य वर्णितवान् अस्ति कालिदासः। कालिदासः कविकुलगुरुः इति वदामः, कविसार्वभौमः इति वदामः। एवं एतस्मिन् श्लोके सः संचारिणी दीपशिखेव रात्रौ इति प्रयोगं कृतवान् किल। अद्भुततया प्रयोगं कृतवान् इति कारणेन पंडिताः अपरं नामकरणं कृतवन्तः। संचारिणी दीपशिखेव रात्रौ इति दीपशिखा कालिदासः इति तस्य अपरनाम, विशिष्टनाम अस्ति। कारणं किं? तस्य काव्ये अद्भुततया दीपशिखायाः वर्णनं कृतवान् अस्ति, विशिष्य संचारिणी दीपशिखेव रात्रौ इति श्लोके। अतः दीपशिखा कालिदासः इति पंडितैः विद्वत्तल्लजैः सः आहूतः। पंडिताः तस्य प्रशंसां कृतवन्तः सन्ति। एवं दीपः मंगलदायकः अस्ति, मंगलं सूचयति दीपः। तया दृष्ट्या सः उक्तवान् अस्ति, यदि दीपस्य प्रकाशः नष्टप्रायः अस्ति अथवा दीपस्य प्रकाशनं नष्टं, तदा तद् अमङ्गलमपि सूचयति। अमङ्गलसूचनसन्दर्भे
दीपस्य प्रयोगं करोति, उपमानरूपेण प्रयोगं करोति कालिदासः। सन्दर्भः अस्ति दशरथस्य वार्धक्यदशा, तस्य जीवनस्य अन्तिमघट्टे सः अस्ति। शीघ्रं तस्य जीवः गमिष्यति, तादृशी अवस्था अस्ति। एवं वर्णयति कालिदासः। निर्विष्टविषयस्नेहः स दशान्तमुपेयिवान् आसीदासन्न निर्वाणः प्रदीपार्चिरिवोषसि। अत्र सः दशरथः निर्विष्टविषयस्नेहः दशान्तम् उपेयिवान् आसन्न निर्वाणः। विषयसुखं सर्वं सः अनुभूतवान् एव। निर्विष्टविषयस्नेहः, संपूर्णतया लोकसुखम्, इन्द्रियसुखं संपूर्णं सः अनुभूतवान्। तादृशः सः दशान्तम् उपेयिवान्, दशायाः शैशवम् इति वदामः, कौमारं, यौवनं, वार्धक्यम् इति दशा भवति। यदा वयसः वर्धनं भवति, वृद्धदशा भवति अन्तिमे, इदानीं वार्धक्यदशा अस्ति। वार्धक्यदशायाम् अपि सः अन्तिमे अस्ति। अतः शीघ्रम् आसन्न निर्वाणः, तस्य मोक्षः भवति। मोक्षस्य समीपे अस्ति, नाम शीघ्रं तस्य जीवः गमिष्यति। अस्मिन् सन्दर्भे उपमानरूपेण कालिदासः दीपं स्वीकृतवान् अस्ति, दीपज्वालां स्वीकृतवान् अस्ति। कथमिव दशरथस्य परिस्थितिः अस्ति? प्रदीपार्चिरिवोषसि, उषसि प्रदीपार्चिः इव। उषःकाले नाम रात्रौ दीपप्रज्वालनं कुर्मः, पूर्णतया ज्वलति दीपः। उषःकाले, अति प्रातःकाले यदा दीपं पश्यामः, दीपस्य परिस्थितिः यथा भवति तथा अस्ति दशरथस्य परिस्थितिः। दीपज्वालनसमये प्रथमं किं कुर्मः? पूर्णतया तैलं स्थापयामः, अनन्तरं तत्र वत्तिकां स्थापयामः, ज्वालयामः। यदा वर्तिकाद्वारा तैलं स्वीकृत्य सम्यक् ज्वलति, यदा तैलं न्यूनं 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 भवति, प्रकाशः अपि न्यूनं न्यूनं भवति। अन्तिमे संपूर्णतया तैलं समाप्तं, केवलं वर्तिका मध्ये एव ज्वलति। तत्रापि अग्रिमभागे, वर्तिकायाः अग्रिमभागे एव ज्वाला अस्ति। सा बहु प्रकाशः अस्ति एव, किन्तु शीघ्रं प्रशमनं भवति, ज्वालायाः प्रशमनं भवति। यथा उषःकाले तैलरिक्तस्य दीपस्य प्रकाशः भवति, तस्य प्रकाशः शीघ्रं प्रशमनं प्राप्नोति, तथा अस्ति दशरथस्य परिस्थितिः।
अस्मिन् श्लोके कः विशेषः इति चेत् उपमेयस्य विशेषणं यदस्ति तद् उपमानस्य अपि विशेषणमस्ति। तद् विशेषणद्वारा सादृश्यं प्रदर्शितवान् अस्ति कालिदासः। दशरथः निर्विष्टविषयस्नेहः दशान्तम् उपेयिवान् आसन्न निर्वाणः। एतत् त्रयं दशरथः एव उपमेयमस्ति। तस्य विषयत्रयं विशेषणत्रयमपि उपमेयसम्बन्धम्। दीपः प्रदीपार्चिः दीपज्वाला तत्रापि विशेषणत्रयम् अन्वयं प्राप्नोति। निर्विष्टविषयस्नेहः, अत्र स्नेहः इति पदस्य अर्थः तैलम् इत्यर्थः। दीपः सम्पूर्णं तैलम् अनुभूतवान् नाम स्वीकृतवान्। इदानीं दीपे तैलं नास्ति इत्यर्थः। दशा नाम वर्तिका। दशरथस्य दृष्ट्या वार्धक्यदशा। अत्र वर्तिका, वर्तिकायाः अग्रिमभागे तिष्ठति दशाया दशान्तं ज्वाला गता अस्ति। अनन्तरम् एवम् अस्ति चेत् किं भवति? आसन्न निर्वाणः, दीपस्य मोक्षः भवति, नाम निर्वापणं भवति। ज्वाला नष्टा भवति, प्रकाशः नष्टः भवति, दीपे विद्यमानजीवः गच्छति। एवं दशरथस्य शरीरे जीवः अस्ति, किन्तु आसन्न निर्वाणः। शीघ्रं सः दशरथः स्वकीय जीवं त्यजति, मोक्षं प्राप्नोति। आसन्न मोक्षः अस्ति इति दशरथस्य अन्तिमकाले या परिस्थितिः आसीत् तां परिस्थितिं वर्णयितुं दीपमेव उदाहरणरूपेण स्वीकृतवान् अस्ति कालिदासः। इतोपि अग्रे रघुवंशे अन्तिमसर्गे अग्निवर्णः इति महाराजः आसीत्। सः रोगपीडितः, रोगकारणात् क्षीणः जातः, कृशः जातः, दुर्बलः जातः। यद्यपि वैद्याः चिकित्सां कुर्वन्ति, किन्तु सः तस्मिन् विषये आसक्तिं न प्रकटयति, अलक्ष्यं करोति। कारणं रोगस्य तीव्रता अस्ति। तस्मिन् सन्दर्भे कालिदासः एकं वाक्यं वदति। वामनार्चिरिव दीपभाजनम्, वामनार्चिः इव दीपभाजनम्। दीपज्वाला अस्ति किल, वामन नाम कृश इत्यर्थः, लघु अस्ति, कृशत्वम् अस्ति। अग्निवर्ण महाराजस्य शरीरे कृशत्वं, दीपेपि कृशत्वम् अस्ति। वामनार्चिः इव दीपभाजनम् इति दीपस्य प्रयोगम् उपमानरूपेण प्रयोगं कृतवान् अस्ति। तत्र पुनः यदा अग्निवर्णः
दिवंगतः अस्मिन् संदर्भे दीपस्य उदाहरणेन सूचयति कालिदासः। प्राचीनकाले चलनचित्रेषु एवं प्रदर्शयन्ति। यस्य कस्यापि मृत्युः भवति, साक्षात् सः मरणं प्राप्तवान् इति न प्रदर्शयति, किन्तु एकः दीपः भवति, दीपस्य प्रशमनं भवति, दीपज्वाला नष्टा भवति, अंधकारः भवति, एवं सूचयति, दीपद्वारा सूचयति। कदाचित् कालिदासात् ते स्वीकृतवन्तः स्युः एतं विषयम्। वैद्ययत्न परिभाविनं गदं न प्रदीप इव वायुम् अत्यगात्। पश्यतु, उपमाने सः वदति दीपः वायुं न अत्यगात्। सम्यक् ज्वलति, तैलमस्ति, सर्वमस्ति, किन्तु वेगेन वायुः वाति, तदा वायुं सम्मुखीकर्तुं दीपः शक्नोति वा? न, से निर्वापनं भवत्येव। एवं अग्निवर्णः गदं, गदः नाम रोगः इत्यर्थः, रोगं सम्मुखीकर्तुम् अशक्तः। अतः यथा दीपस्य निर्वापनं भवति, एवं अग्निवर्णस्यापि जीवनं समाप्तं भवति इति। जीवनं समाप्तम् इति साक्षात् न उक्तवान्, दीपस्य परिस्थितिम् उक्त्वा अग्निवर्णस्य परिस्थितिं निवेदितवान् अस्ति, सूचितवान् अस्ति कालिदासः। तत्र एतदेव वाक्यमस्ति, न प्रदीप इव वायुम् अत्यगात्। प्रदीपः वायुं न अत्यगात्। वायुः यदा वाति, वायुं सम्मुखीकर्तुं प्रदीपः न शक्नोति, नाम दीपस्य प्रशमनं भवति। एवं महाराजः अग्निवर्णः रोगं सम्मुखीकर्तुम् अशक्तः, नाम दिवंगतः। एवं मंगलदृष्ट्यापि दीपस्य प्रयोगं कृतवान् अस्ति उदाहरणरूपेण। एवं कुत्र शोकः अस्ति, शोकसन्दर्भे अपि कालिदासः दीपस्य प्रयोगं कृतवान् अस्ति। एवं तस्य उदाहरणं पश्यामः, मंगलं वा अमंगलं वा तद् न, सन्दर्भः उचितसन्दर्भः अस्ति, तत्र उचितरूपेण प्रयोगं करोति, उदाहरणं ददाति। अतः समर्थः अस्ति कालिदासः। दीपः इति एकं वस्तु, किन्तु सन्दर्भानुगुणं मङ्गलकरत्वमपि प्रदर्शयति, अमङ्गलत्वमपि प्रदर्शयति। कारणं सन्दर्भः भिन्नः, अवसरः भिन्नः। अतः प्रतिभाशाली अस्ति कालिदासः। तेन कारणेन एव एतादृशं सः वर्णयितुं शक्तवान् अस्ति। तादृशश्लोकान् पठित्वा वयम् आनन्दम् अनुभवामः। एवम् अन्यदृष्ट्या कथं कालिदासः श्लोकान् रचितवान्, तत्र उपमायाः उपयोगं कथं कृतवान् अस्ति इति अग्रिमवर्गेषु पश्यामः। तावता धन्यवादान् निवेद्य विरमामि। वदतु संस्कृतं, जयतु भारतम्। नमस्कारः।